इदानीं राजेश्वर शर्माणः वैशेषिकशास्त्रे इतोपि अस्ति ते सूचनां यच्छन्ति ते सूचयन्ति नमस्सभायै श्रीगुरुभ्यो नमः उपस्थितान् प्रणम्य वैशेषिकशास्त्रे प्रशस्तपादभाष्ये कर्मनिरूपणम् इति विषयः कर्मनिरूपणं कर्मणः निरूपणं क्रियते तत्र विषयद्वयमस्ति यत् दिनकर्यादिषु उत्क्षेपणादीनां नाम उत्क्षेपणत्वादीनां जातित्वं नास्ति इति उक्तं पञ्चधा विभागस्तु तत्र तैः कृतः वस्तुगत्या नास्ति सर्वेषां गमने एव अन्तर्भावः केवलं कर्म गमनादेव लभ्यते अतः अयं विभागस्तु वस्तु वास्तविकः न केवलं ऋषिभिः उक्तः इति आदरणीयः इति उक्तमस्ति किन्तु अत्र प्रशस्तपादभाष्ये तु तेषां जातित्वं व्यवस्थापितमस्ति इति एकः विषयः एवम् अपरः विषयः तत्र कथं कर्मणः उत्पत्तिः भवति इति नाम तत्र द्वैविध्यं कृतमस्ति तैः एकं कर्म प्रयत्नजन्यम् एकं कर्म प्रयत्न अजन्यं नाम तत्र संयोगगुरुत्वद्रवत्व इत्यादिभिः जायते इति कश्चिद् विचारः अस्ति तत्र आत्मधिष्ठितं कर्म कथम् उत्पद्यते आत्माधिष्ठितपदार्थे कर्म कथम् उत्पद्यते इति समीचीनतया किञ्चित् विवरणमस्ति इति विषयद्वयं प्रतिपादनीयमस्ति अत्र तत्र प्रथमतः कर्मणः नाम पञ्चानामपि कर्मणां किञ्चित् साधर्म्यं प्रतिपादितं तैः त्रयोदश असाधारणधर्माः प्रतिपादिताः तत्र कर्मत्वसम्बन्धः ततः परम् एकद्रव्यवत्वं मूर्तद्रव्यवत्वं वत्वं नाम वृत्तित्वम् इत्यर्थे तेषां प्राचीनानां प्रयोगः तथा क्षणिकत्वम् एवं स्वपराश्रय समवेतकार्यारम्भकत्वं संयोगविभाग अनपेक्षकारणत्वं संयोगनाश्यत्वं इतोपि क्षणिकत्वम् इत्यादि स्वपराश्रयसमवेतकार्यारम्भकत्वं नाम कर्मणः यदधिकरणम् एवं यद् अनधिकरणं संयोगं जनयति इत्यत्रैव तात्पर्यम् एवं तत्र अन्ततो गत्वा एकम् उक्तं प्रतिनियतजातिसम्बन्धः इति स्वपराश्रित इत्यस्य अभिप्रायः कः नाम यत् यः संयोगः अस्ति सः संयोगः तदेव इदानीं कर्म कथं भवति कर्मणः यदधिकरणं कर्मणः यदधिकरणं एवं कर्मणः यद् अनधिकरणम् उभयत्रापि तेन कर्मणा संयोगः उत्पाद्यते इति स्वाश्रय स्व अनाश्रयसमवेतं यत् कार्यं संयोगरूपं तज्जनकत्वं कर्मणः अस्ति इति स्वपराश्रयसमवेतकार्यारम्भकत्वं यन्त्रे वदतु भोः लक्षणं रोचते खलु भोः व्यावर्तकाः तदस्ति चेत् न न मया अत्र आक्षेपः न क्रियते एतैः यः अर्थः प्रतिपाद्यते सः अनया पङ्क्त्या अस्माभिः कथं लब्धुं शक्यते इति यत्नः क्रियते यदि स्वपराश्रित इति उच्यते चेत् स्वपदार्थस्य पुनः मर्यादा भवति स्वपदेन कर्म एव ग्राह्यम् अनारम्भकत्वं चेत् पुनः आरम्भकत्वं चेत् पुनः स्वपदार्थे अपेक्षते खलु आश्रयस्य उभयत्रन्वयः द्वन्द्वादेशन्वयः द्वन्द्वः
स्वाश्रय भिन्न स्वावधिकं यत् स्वावधिकायाः स्वाश्रयः मया इदं किमर्थं पृष्टमासीत् संयोगः संयोगः पूर्वेद्यो चिन्तितः तत्र इदं गच्छेत् वा सत्यं संयोगः संयोगः यः वर्तते तस्य यः जनकः अस्ति तर्हि संयोगोऽपि स्वाश्रयेऽपि कार्यं अत्र कथं भवति चिन्तयति स्वभिन्नेऽपि कार्यं जनयति न अस्तु तर्हि संयोगस्य एषः स्वभावः जातः किञ्चित् प्रतिपादयामि अत्र एतेषां रीतिः कथं भवति इमानि लक्षणानि तु बहुत्र अतिव्याप्तानि भवन्ति तत्र अत्यन्तं स्थूलान्येव इमानि लक्षणानि सन्ति कन्दल्यादिषु परिष्कारः कश्चित् क्रियते नाम तत्र इदानीं स्वपराश्रयसमवेतकार्यारम्भकत्वमेव इति एवं क्रियते इदानीं संयोगस्य कथं भवति तत्र संयोगः सर्वदा नियमेन स्वपराश्रयसमवेतकार्यारम्भकः एव इति न भवति इति एवं रीत्या क्रियते नाम एतद् असामानाधिकरण्यं निवेशनीयं भवति संयोगः अस्ति संयोगेन किं जायते शब्दः जायते अभिघातः अस्ति अभिघातेन शब्दो भवति इदानीं शब्दस्तु नियमेन स्वाधिकरणे नैव भवति अथवा स्वाधिकरणे कुत्रचिदेव भवति आकाशः संयोगस्य अधिकरणमपि आकाशः तर्हि स्वपराश्रयसमवेतकार्यारम्भकत्वं नागतं भग्नं अतः तस्य सः न धर्मः सः कुत्रचित् सामानाधिकरण्यं भवतु क्लेशो नास्ति किन्तु स्वपराश्रयसमवेतकार्यारम्भकत्वमेव इति उक्तं चेत् कर्मणः इदं तु रूपं न कुत्रापि व्यभिचरति संयोगस्य तु व्यभिचरति इति कृत्वा एतेषां लक्षणानां सर्वत्र गतिः चिन्त्यते स्वाश्रयः दण्डीभैर्यादे भवेत् खलु असमवायिकारणमिति स्वीक्रियते एवम् इति भेरिदण्डसंयोगः स्वीक्रियते चेत् तर्हि सुतरां नास्ति इदं नाम शब्दाधिकरणं तु आकाशः एव संयोगस्य अधिकरणं सुतराम् आकाशः तस्य संयोगस्य अधिकरणं न भवति इति कृत्वा इदं रक्षणं तत्र न समन्वेति इति उच्यते अतः इमान् अत्र यत्र अपेक्षितं तत्र सावधारणत्वं सम्पादनीयम् नाम एतेषां लक्षणानाम् एतदेव कुत्रचित्तु लक्षणत्रयं मिलित्वा इदानीं मूर्तवृत्तित्वम् इति स्वीकृतं मूर्तवृत्तित्वं केवलं कर्मणः नास्ति बहुत्र वर्तते तर्हि क्षणिकत्वे सति मूर्तवृत्तित्वं तदपि व्यभिचरति बहुत्र इत्युक्तौ एवं नाम तेषां तैः किञ्चित् उक्तमस्ति तत्र कन्दलीकारादिभिः तेषां योजनं कृतमस्ति तत्र इदानीं यत् यः एकः असाधारणधर्मः उक्तः प्रतिनियतजातियोगित्वम् इति प्रतिजातियोगित्वं जातिसम्बन्धः इत्यर्थः तर्हि प्रतिनियतजातियोगित्वं नाम कर्मत्वव्याप्यजातिवैशिष्ट्यम् इत्यर्थः कर्मत्वमिति जातिविशेषः तद्व्याप्यजातयः उत्क्षेपणत्वम् अपक्षेपणत्वम् इत्यादि पञ्चजातयः भवन्ति तज्जातियोगित्वं प्रत्येकं कर्मणः अस्ति उत्क्षेपणस्य अपक्षेपणस्य अङ्गीकारपक्षे इति इदानीं तत्र इति उक्त्वा मध्ये पञ्चधा विभागः कृतः उत्क्षेपणं नाम किं तत्र नाम येन कर्मणा ऊर्ध्वदेशेन सह संयोगः जायते अधोदेशेन सह विभागः जायते इत्यादिरीत्या निरूपणं कृत्वा एतेषां पञ्चानामपि कर्मणां पुनः द्वैविध्यं प्रतिपादितम् एकं सप्रत्ययजन्यत्वं सत्प्रत्ययजन्यत्वम् असत्प्रत्यय सत्प्रत्ययत्वम् असत्प्रत्ययत्वम् इति द्वेधा विभागः कृतः तत्र सत्प्रत्ययत्वं नाम प्रयत्नजन्यत्वम् असत्प्रत्ययत्वं नाम प्रयत्नत्वं सत्प्रत्ययत्वम् इत्येव तेषां पदमस्ति
सन्निधि प्रत्ययः यस्य सत्प्रत्ययः तस्य अर्थं न जानामि तस्य व्याख्यानम् एवं कृतं प्रयत्नजन्यत्वम् इति तस्य व्याख्यानम् इति स्यात् कदाचित् न तथा नास्ति कुत्र मया बहुत्र दृष्टं सत्प्रत्ययत्वम् असत्प्रत्ययत्वम् प्रत्यय पूर्वकत्वम् इति स्यात् प्रत्ययो नाम ज्ञानं तत्र ज्ञानपूर्वकत्वं नाम अन्ततो गत्वा प्रयत्नपूर्वकत्वे पर्योगस्यति तद् इति नाम ज्ञात्वा यत्र क्रिया क्रियते खलु ज्ञानमिच्छा कृतिः प्रयत्नः सः सत् प्रत्ययः नाम इति परन्तु सर्वस्यापि ज्ञानपूर्वकस्य प्रयत्नजन्यत्वनियमो नास्ति न यस्य कर्मणः ज्ञानपूर्वकत्वमस्ति तस्य प्रयत्नजन्यत्वनियमो पूर्वं सन् प्रत्ययः यस्य मया अत एव दृष्टं तत्र व्योमशिवाचार्याणाम् एकं व्याख्यानमस्ति व्योमवति इत्येव उक्तं सर्वत्रापि इदं पदद्वयमेव अस्ति नवीनदीक्षा वर्तते उपस्कारवृत्तिः नव्यन्यायशरण्या अस्ति तत् तदपि दृष्टं पुस्तकत्रयं दृष्टं मया एक कन्दली दृष्टा व्योमवती दृष्टा एवम् इदं सूत्रोपस्कारोपि दृष्टः एवं सूत्रोपस्कारोपि दृष्टः सर्वत्रापि अस्ति किञ्चित् स्यात् तथा वक्तुं सत्प्रत्ययत्वम् तर्हि सत्प्रत्ययत्वम् एवम् असत्प्रत्ययत्वं तस्य निरूपणमेवं कृतं प्रयत्नजन्यत्वं प्रयत्न अजन्यत्वम् इति तथा च एवं विभागं कृत्वा अयं विभागः कुतः उच्यते इत्युक्तौ मया येषां प्रयत्नजन्यत्वमस्ति तेषाम् अग्रे निरूपणं कर्तव्यमस्ति इदानीं तत्र किमुच्यते तत्र प्रतिनियतजातियोगित्वम् इति यत् यः असाधारणधर्मः उक्तः तत्र किमपि प्रमाणं नास्ति इति आक्षिप्यते कुतः इत्युक्तौ सर्वत्रापि गच्छति गच्छति इत्येव प्रत्ययो भवति अतः उत्क्षेपणत्वादीनां जातित्वं नास्ति इति कृत्वा प्रतिनियतजातियोगित्वम् एतेषाम् किं पञ्चानामपि असाधारणधर्मः भवितुं नार्हति यथा ऊर्ध्वं प्रयोगाः वर्तन्तां किन्तु तत्र पर्यायशब्दः कः भवति इत्युक्तौ ऊर्ध्वं गच्छति अधो गच्छति एवमपि पर्यायः भवति इति कृत्वा पाकं करोति इति पर्यवसानं तत्रैव भवति इति कृत्वा सर्वत्र गमनप्रत्ययः एव अन्ततो गत्वा सम्भवति इति कृत्वा उत्क्षेपणत्वादीनां जातित्वमेव नास्ति गमनत्वेनैव नाम गमनत्वमिति कर्मत्वपर्यायः इति किञ्चित् आलोच्य इदानीम् आपाद्यते तर्हि इदानीं वस्तुतः प्रयत्नपूर्वकस्यैव कर्मणः उत्क्षेपणत्वं न न उत्क्षेपणत्वम् इति इदानीं नास्ति तदेव अग्रे प्रयत्न सः विषयः अग्रे निरूप्य प्रतिनियतजातियोगित्वम् इति परिष्कारः प्रतिनियतजातियोगित्वम् इति परिष्कारः अत्र व्याप्तजातीनाम् अस्वीकारात् अयं नियमः इदम् अयं यः असाधारणधर्मः सः अत्र न घटते इति आशङ्का कृता इदानीं प्रतिनियतजातियोगित्वं लक्षणमपि गमयितुं शक्यते खलु प्रतिनियतत्वं नाम व्याप्यजातिः इत्यर्थः इत्येव अर्थः कर्मत्वव्याप्यजातिः प्रतिनियतत्वं व्याप्यत्वं कथं भवति प्रतिनियतं प्रत्येकं वृत्ति इदानीं तत् पदात् मया वक्तुं न शक्यते तेषां पदानि तेषां मनसि व्याप्यजातयः सन्ति इति कृत्वा तत्र व्याख्याने व्याप्यजातयः इति लिखितम् अत एव तदेव साधकं वृत्तिः इत्युच्यते चेत् गमनत्वमपि प्रत्येकं वृत्तिः अस्ति तर्हि इदम् अनपेक्षितं भवति कुतः इत्युक्तौ प्रतिनियतजातियोगित्वं द्रव्यादिष्वपि वर्तते तर्हि प्रतिनियता जातिः सत्ता सा सर्वत्र वर्तते एव खलु परन्तु एतद् असाधारणलक्षणं कर्म न स्यात् यस्माद् असाधारणधर्मप्रसङ्गे इदं लक्षणमुक्तम् अत एव तैः कर्मत्वव्याप्यजातिसम्बन्धित्वम् इति प्रतिनियतजातियोगित्वम् इत्यस्य अर्थः वर्णितः प्रतिनियतजातिपदेन या काश्चन जातयः न स्वीक्रियन्ते अपि तत्रैव प्रतिनियताः इति वक्तव्यम् एवम् इदम् उत्क्षेपणादौ प्रतिनियता जातिः गमनत्वमेव जातिः भवति खलु न उत्क्षेपणादौ प्रतिनियता न भवति खलु अपक्षेपणे अपि वर्तते
उत्क्षेपणे अपि वर्तते अपक्षेपणे अपि वर्तते केवलम् उत्क्षेपणे विद्यमाना जातिः इति एवं नियतत्वं नाम नियतदेशवृत्तित्वं नियतदेशवृत्तित्वं नाम उत्क्षेपणत्वम् उत्क्षेपणमात्रे वर्तते तद् अन्यत्र न वर्तते इति अभिप्रायत्वं नाम नियतदेशवृत्तित्वं व्याप्य जातो पर्यवसानम् तदा उक्तं तथा न भवता एवं कथम् उच्यते तत्र वर्गशः प्रत्ययानुवृत्ति किं प्रत्ययः अनुवृत्तिप्रत्ययः दृष्टः एवं व्यावृत्तिप्रत्ययोऽपि दृष्टः इति वर्गशः दृष्टः नाम तत्र यत्र कुत्रापि उत्क्षेपणं भवति चेत् तर्हि तत्र उत्क्षेपणम् इति व्यवहारः दृष्टः उत्क्षेपणमिति व्यवहारः कृतः उत्क्षेपणं करोति इति एवं तादृशप्रयोगः अपक्षेपणे न भवति न दृष्टः इति कृत्वा उत्क्षेपणमिति किं यत् यः वर्गः अस्ति कश्चित् वर्गः वर्गः नाम समुदायः तत्र अनुवृत्तिप्रत्ययो दृष्टः तद्भिन्ने तु व्यावृत्तिप्रत्ययो दृष्टः इति एतद्योगात् नाम अनुगतधर्मः कश्चित् सिध्यति स च जातिः इति स्वीक्रियते किन्तु एवमुच्यते चेत् तर्हि अनया रीत्या केवलम् उत्क्षेपणत्वम् अपक्षेपणत्वम् आकुञ्चनत्वम् एवं प्रसारणत्वम् एतेषामेव जातित्वं न स्यात् इत्युक्ते अन्येषामपि नाम भ्रमणत्वं रेचनत्वम् इत्यादीनामपि जातित्वं स्यात् यत्र यत्र व्यवहारः तत्र सर्वत्रापि तर्हि वर्गशः अनुवृत्तिव्यावृत्तिप्रत्ययौ तत्र भवतः इति कृत्वा इदानीं तत्रापि जात् नाम तादृशव्याप्यजातिः सिद्ध्येत् इति पञ्चत्वव्याघातः स्यात् इति उक्त्वा तथा न तत्र तु सः व्यवहारः कार्यभेदप्रयुक्तः इति उच्यते नाम तत्र सः यथा तत्र वायवादिषु उच्यते खलु एकैव वायुः कार्यादिभेदेन नानासंज्ञां लभते तद्वदेव इदं यद् भ्रमणादिकं यदस्ति खलु तस्य कार्यभेदेनैव भ्रमणमिति संज्ञा न तु तत्र जाति किं तत्र जात्या भ्रमणादिप्रयोगः न क्रियते कार्यभेदो नाम तत्र भ्रमण इति तत् प्रतिपादयामि सञ्चरविशेषः भ्रमणमिति तैः एवं प्रतिपादितं पार्श्वतः पौनःपुन्येन समानदेशप्राप्तिः तदेव पार्श्वतः देशसंयोगः इति एवं रीत्या तर्हि तेषामपि जातित्वं सिद्ध्येत् इत्युक्तौ यदि तेषां जातित्वं निराक्रियते कार्यभेदादेव तत्र संज्ञाभेदः यदि अङ्गीक्रियते चेत् तर्हि तुल्यन्यायेन उत्क्षेपणत्वादीनामपि जातित्वं मास्तु कार्यभेदादेव संज्ञाभेदः अस्तु इत्युक्तौ तदा उच्यते इदानीम् अनुवृत्तिप्रत्ययः व्यावृत्तिप्रत्ययश्च उभयत्रापि समानः अयं प्रत्ययः कदाचित् जात्या नाम कुत्रचित् जात्या उपपादनीयः कुत्रचित् कार्यभेदे नाम कार्यप्रयुक्तः अनुवृत्तिप्रत्ययः वक्तव्यः तत्र किमुच्यते यत्र जातिबाधकमस्ति तत्रैव जातिः न स्वीक्रियते यत्र जातिबाधकं किमपि नास्ति तत्र तु स्वीकर्तुं शक्यते तदर्थं यदि निष्क्रमणत्वादीनां यदि जातित्वं स्वीक्रियते तर्हि साङ्कर्यं भवति इति उच्यते कथं तैः एकं स्थलं प्रतिपादितं तत्र किम् अपवरकद्वयमस्ति अस्मिन् अपवरके एकः मनुष्यः उपविष्टः अपवरकान्तरेपि एकः मनुष्यः उपविष्टः अस्ति तृतीयः मनुष्यः एतस्मादपवरकात् अपवरकान्तरं गच्छति यदा सः गच्छति तदा अस्मिन् अपवरके यः उपविष्टः तस्य एवं प्रत्ययो भवति अयं किं बहिर्गच्छ नाम किं निष्क्रामति निष्क्रामति तस्य तु प्रविष्ट इति प्रत्ययो भवति तर्हि इदानीम् अयं यः प्रत्ययः अस्ति तदा तर्हि एकस्मिन्नेव कर्मणि किमागतं निष्क्रमणत्वम् एवं किं प्रवेश तत्र किं प्रवेशत्वं वा वक्तुं प्रवेशत्वं वक्तुं शक्यते नाम निष्क्रमणत्वम् एवं प्रवेशत्वम् इति जातिद्वयसमावेशः जातः यदि जात्यङ्गी क्रियागतः धर्मः क्रियाकृतः धर्मः
एवम् इदं भवति यदि तत्र प्रतिसीरा द्यपसारणे कृते प्रतिसीरं नाम जवनिका कुड्यकुसूलादि इति उक्तं तत्र नाम इदं यदि स्थलं केनचित् पिहितं भवति चेदेव जातिद्वयं न भवति चेदपि क्षतिर् नास्ति खलु जातिद्वय जातिद्वय प्रसङ्गः इति दोषाय न भवति अत्र इत्युच्यते जातिद्वयं नास्ति साङ्कर्यापेक्षया तुल्यत्वमेव भवति निष्क्रमणत्वं प्रवेशत्वं यत्र यत्र न यत्र यत्र प्रवेशत्वं तत्र निष्क्रमणत्वं भवत्येव यः कश्चित् पुरुषः यत्र कश्चित् प्रविशति चेत् कस्मात् देशः निष्क्रामति न ग्रह भवान् इदानीं प्रकोष्ठमादाय चिन्तयति प्रविशत्येव निष्क्रमणत्वं आचार्यः आचार्यः अहम् आचार्यः अत्यन्ताभावसामानाधिकरणे उपवादितुं न शक्यते इति उच्यते कुतः कुतः न शक्यते न यत्र निष्क्रमणत्वाभावः तत्र प्रवेशत्वं कुत्र वर्तते रिक्तः देशः अस्ति तत्र प्रविष्टः इति प्रत्ययो न भवति इति उच्यते आचार्यः तैः कथं प्रतिपादितं यत्र स्थलं यत्र स्थलं केनचित् पिहितं भवति खलु तत्रैव प्रविष्टो वा ततः एव निष्क्रान्तः इति वा प्रत्ययो भवति यत्र रिक्तं स्थलमस्ति केनापि पिहितं नास्ति परितः पिधानं नास्ति तस्मिन् स्थले अयं प्रविष्टः अथवा अयं निष्क्रान्तः इति प्रवेशो इति व्यवहारो न भवति इति कृत्वा यत्र एकस्माद् अपवरकात् प्रवेशो नाम उत्तरसंयोगमात्रं न उत्तरसंयोगमात्रम् इति न यत्र यत्र प्रवेश यत्र यत्र प्रवेश इति व्यवहारः वर्तते प्रवेश इति व्यवहारः सापेक्षः खलु कस्माच्चित् आगतः प्रविष्टः खलु कस्माच्चित् निष्क्रामति तस्मात् पिधानम् इति मन्यते इदानीं वाराणसी किञ्चित् क्षेत्रं तत् क्षेत्रे बुद्धिकृतं पिधानम् आलोच्य अपि वाराणस्यां प्रविष्टः इति प्रयोगः भवति इति चिन्तयति अतः पिधानं नाम भित्तिभिरेव पिधानम् इति नापेक्षते यस्मात् नियमतः जातिद्वयं भविष्यति नगरात् निष्क्रम्य प्रविष्टः इति सर्वथा न भवति तैः किम् उक्तम् इदानीम् इदे कथं भवति यदा किमपि जवनिकादिकम् अपसारितं तदा नापि प्रवेश इति प्रवेशप्रत्ययो भवति नापि निष्क्रमप्रत्ययो भवति इति उक्तं तैः अतः नाम तेषां बुद्धौ किमस्ति केनचित् मूर्तेन यदि किं पिधानमस्ति तदा एव प्रवेश इति व्यवहारः तैः क्रियते इदानीं यत्र मूर्तेन केनचित् पिधानं नास्ति तस्मिन् स्थले प्रवेश इति यः व्यवहारः भवेत् कथं यदि एतैः उक्तरीत्या यदि भवति चेत् सः गमनमात्रे एव प्रयुज्यते नाम इतः सः तत्र गतः इत्यस्मिन् अर्थे एव सः प्रयुज्यते न तु तत्र प्रवेश इति पदस्य मुख्यः अर्थः इति उच्यते इति इति तस्मात् साङ्कर्यं भवति इति कृत्वा प्रवेशत्व निष्क्रमणत्वादीनां जातित्वं नास्ति एवं रीत्या तु उत्क्षेपणस्य नास्ति नाम यन्त्रे वद
ब्रह्मणत्वस्य केन सहस्त यस्मात् पूर्वं ब्रह्मणत्वं एव जातिः इति आपादितमासीत् खलु ब्रह्मणत्वस्य केन सह साङ्कर्यम् परिभ्रमणं नाम तत्र एवं स्वीक्रियते परितः यथा तत्र अग्रे एकं तैः उदाहरणं यत्र यत्र जातिबाधकं नास्ति तत्र विलक्षण कार्यकारित्वं कार्यभेदादि न जातिबाधकम् अस्ति चेत् सः व्यवहारः जातिभेदः नास्ति चेत् जात्या एव इत्येव तेषां यत्र विलक्षण कार्यकारित्वम् अस्ति तेषामाशयः कः भवतु प्रवेशत्वं निष्क्रमणत्वम् अनयोः साङ्गर्यं भवतु जातित्वं मास्तु भ्रमणत्वस्य का गतिः विलक्षणकार्यकारित्वम् अस्ति किन्तु तत्र साङ्गर्यादिकम् उपपाद्यते वा उपपादनीयम् अन्यथा अविभागः आगतः खलु इतोपि तेषां कः आशयः इदानीम् उत्क्षेपणम् अपक्षेपणम् आकुञ्चनमेवं प्रसारणम् एतेषां चतुर्णां कीदृशी स्थितिरस्ति इत्युक्तौ तेषां नियतदिग्विशेषावच्छिन्नकार्योत्पादकत्वम् इति एकः धर्मः अस्ति नाम नियमेन तत्र उत्क्षेपणञ्चेत् तत्र ऊर्ध्वदेशसम्बद्ध कार्यारम्भकत्वमेव तेषां दृष्टम् इदानीं भ्रमणं वा भवतु प्रवेशनं निष्क्रमणं यत्किमपि भवतु तेषां नियतदिग्विशेषावच्छिन्न कार्यजनकत्वं नास्ति इति कृत्वा अनियत नाम नियतः कः ऊर्ध्वज्वलनस्यापि नियमेन ऊर्ध्वदेश तादृश ऊर्ध्वजसंयोगप्राप्त्यनुकूलत्वं तस्य वर्तते ऊर्ध्वज्वलनम् इति तत्रापि नियमेन ऊर्ध्वमेव ज्वलति खलु अधः ज्वलति इति नोच्यते तर्हि तत्रापि उत्क्षेपणसदृशता समायाति इदानीं उत्क्षेपणं तैः उक्तं नियमेन ऊर्ध्वदेशगमनार्थम् अपेक्षितम् अपेक्षिता या क्रिया तस्य उत्क्षेपं तु उक्तम् इदानीम् अन्येषां तु तथा विधता नास्ति भ्रमणादीनाम् इति उक्तं परन्तु ऊर्ध्वज्वलनस्यापि नियतदेश स्थितिरस्ति खलु इति तिर्यग्गमनस्यापि तथा नाम कः तत्र नियतदेश ऊर्ध्वदेश एव ऊर्ध्वज्वलनम् तावता उत्क्षेपणादीनां किञ्चित् वैलक्षण्यम् उपपाद्यते अन्य क्रियापेक्षया नाम किं तत्र नियतदेशः अस्ति इति ऊर्ध्वज्वलनमिति अत एव ऊर्ध्व इति शब्दस्वारस्यमेव तत् शब्दस्वारस्यबलादेव ऊर्ध्वज्वलनम् इति तिर्यग्ज्वलनं वा अधोज्वलनं वा इति न प्रयुज्यते प्रयत्नपूर्वक तैः उभयथा इदमेव तद् आरम्भे किञ्च इदानीं जातिबाधके खलु विचारः तत्र तु नियतमूर्त सम्बन्धादिकं प्रवेशयितुं न शक्यते खलु आरब्धं कथम् इत्युक्तौ यत्र जातेः बाधः तत्र तावत् कर्मभेदेन व्यवहारभेदः इत्येव खलु आरब्धः तर्हि परिष्कारे कृते जातिबाधकं तु न लब्धम् उत्क्षेपणत्व अपक्षेपणत्व आकुञ्चन प्रधानत्वानां चतुर्णामपेक्षया वैलक्षण्यमस्ति एते तु तेषामेव जातित्वम् इति अस्ति खलु तेषामेव जातित्वम् इति साधनीयमस्ति उत्क्षेपणत्वादीनामेव जातित्वं भ्रमणत्वादीनां तु न जातित्वम् इति साधनीयं खलु तर्हि नियतमूर्तसंयोगादिकम् उक्त्वा जातिबाधकं न स्यात् खलु इदानीं यद्यपि बाधकं तत्र नास्ति अनुगतप्रतीतिः अस्ति चेत् जातिः सिद्ध्यति कथं जातम् अनुगतप्रतीतिस्तु कार्यभेदेनापि वर्णयितुं शक्यते न जातिबाधके खलु कार्यभेदेन वर्णीया प्राथम्यं तु जातौ तर्हि तत्र बाधकं तु क्लुप्तमेव अस्ति किं जातिबाधकं तत्र परिष्कारः कर्तव्यः इति आगतं गमनत्वेन साङ्कर्यं गमनत्वमपि कर्मत्वं व्याप्य जातिविशेषः स्वीक्रियते पाञ्चविध्यमिति
उच्चेपणत्वादीनां साक्षाद्व्याप्यत्वमेव गमनत्वम् इति जातिविशेषः कर्मत्वव्याप्यः कर्मत्वसाक्षाद्व्याप्यः कश्चित् अतिरिक्तः नाम मया अत एव आरब्धमिदं तत्र किं भवति ये अनियतदिग्विशेषावच्छिन्नकार्योत्पादकाः सन्ति तेषां तु गमनत्वम् इति एकं सामान्यं स्वीक्रियते ये नियतदिग्विशेषावच्छिन्नकार्योत्पादकाः भवन्ति तत्र तु किमपि एकं किञ्चित् किञ्चित् कर्मत्वव्याप्यत्वं भ्रमणस्य कर्मत्वव्याप्यव्याप्यत्वम् अन्येषाम् इति इदानीं भ्रमणत्वादीनां कथं स्यात् यद्यपि जातित्वं भवेत् किन्तु गमनत्वव्याप्यत्वमेव तत्र स्वीक्रियते साक्षाद्व्याप्यत्वं भ्रमणत्वादीनां पुनः न भवितुमर्हति अनियतदिग्विशेषावच्छिन्नकार्योत्पादककर्मणि एव स्वीक्रियते कर्मत्वं तु सर्वसाधारण्येन उत्क्षेपणे अपक्षेपणे आगन्तने प्रसारणे गमने उत्क्षिपति इत्यनेन उत्क्षेपणत्वं भवतु ऊर्ध्वं गच्छति इत्यनेन गमनत्वं भवति तैः किम् उक्तम् ऊर्ध्वं गच्छति इति प्रयोगस्तु आचार्यः गौणः इति उच्यते ऊर्ध्वं गच्छति इति प्रयोगस्तु गौणः इति उच्यते भ्रमणस्थले एवमेव खलु जातम् नीचैर्गच्छत्युपरि च दशा इति गौणप्रयोगः नीचैर्गच्छत्युपरि च दशा चक्रमेण क्रमेण इति गौणप्रयोगः यदा कर्मत्वव्याप्यं गमनत्वं गमनत्वव्याप्यं च भ्रमणत्वम् इति रीतिः यदि स्वीक्रियते चेत् इयं रीतिः उत्क्षेपणादौ अपि स्वीकर्तुं बाधकं किम् इदानीं भ्रमणे भ्रमणत्वं जातिः इति तु जातिः वारयितुं न शक्यते भ्रमणत्वं जातिः इति तु वारयितुं न शक्यते इति प्राप्तौ किं कृतम् इत्युक्तौ कर्मत्वस्य साक्षाद् व्याप्या जातिः गमनत्वं गमनत्वस्य च व्याप्यं भ्रमणत्वम् इति भ्रमणत्वस्य कर्मविभाजकत्वं नास्ति इति स्वीकृतम् तथा च एवं स्थिते उत्क्षेपणत्वमपि कर्मत्वव्याप्य गमनत्वव्याप्य व्याप्यं भवतु न भवति इदं कथं वारणीयं कथं वार्यते इत्युक्तौ यस्मात् ऊर्ध्वं गच्छति इति तु प्रमाणमस्ति अयं प्रयोगः कस्मात् अन्यथा नेतव्यः उत्क्षिपति इत्यत्र ऊर्ध्वं गच्छति इत्यर्थः न स्यात् न उत्क्षिपति इत्यत्र उत्क्षेपणत्वेन भवतु सः व्याप्यव्याप्य जातिविशेषः अस्ति एव उत्क्षिपति इत्यस्य ऊर्ध्वं गच्छति इत्यादि नार्थः ऊर्ध्वं गमयति भवति यथा अग्नेः ऊर्ध्वगमनं भवति तथा कन्दुकस्य ऊर्ध्वगमनं न तर्हि आचार्यः क्रियाद्वयं स्यात् खलु ऊर्ध्वं गच्छति गमयति द्वयमस्ति कन्दुकस्य अन्या तु चैत्रस्य अन्तिमं किमस्ति लक्षणम् अत्र कथं तेषाम् आशयः अस्ति इत्युक्तौ तैः कर्मणः द्वैविध्यं कृतमस्ति किञ्चित् कर्म नियतदिग्विशेषविशिष्टकार्यारम्भकं किञ्चित् कर्म तु अनियतदिग्विशेषविशिष्टकार्यारम्भकमिति तत्र ये नियतदिग्विशेषविशिष्टकार्यारम्भकाः तत्र कर्मत्वव्याप्यजातिः उत्क्षेपणत्वादिरूपा स्वीक्रियते एवम् अनियतदिग्विशेषविशिष्टकार्यारम्भकाणां सर्वेषां गमनत्वेन अनुगमः क्रियते इति तेषां रीतिः अत एव तदुपरि तैः ऊर्ध्वज्वलने व्यभिचारः उद्भावितः ऊर्ध्वज्वलने भवेत् भ्रमणादिषु यः क्लेशः अस्ति स तु वारितो भवति अनया रीत्या नाम गमनत्वव्याप्यत्वमेव भवति इति कृत्वा नियतदिग्विशेषविशिष्टकार्यारम्भकत्वं ऊर्ध्वज्वलने भवितुम् अर्हति इति एवम् इति उक्तं तर्हि एवं रीत्या अन्ततो गत्वा उत्क्षेपणत्वम् अपक्षेपणत्वम् आकुञ्चनत्वं प्रसारणत्वम् एतेषां जातित्वं स्वीक्रियते एवम् अपरं गमनत्वस्यापि जातित्वं स्वीक्रियते इति रीत्या एवं पाञ्चविध्यं व्यवस्थापितम् इदानीं यत्र यः विभागः कृतः अस्ति तत्र सप्रत्ययत्वम् असत्प्रत्ययत्वम् इति
तत्र सत्प्रत्ययस्थले नाम सत्प्रत्ययं कर्म कथम् उत्पद्यते शरीरसम्बद्धि इति एकं विषयद्वयं प्रतिपाद्यते. तत्र इदानीं प्रथमतः हस्ते क्रिया कथम् उत्पद्यते इत्युक्तौ हस्ते गुरुत्व नाम तेषामेव आशयः गुरुत्वम् अपेक्षितं. क्रिया कापि उत्पादनीया चेत् तत्र गुरुत्वम् अपेक्षितम् एवं जलादिषु द्रवत्वम् अपेक्षितं. यत् प्रवहति तत्र द्रवत्वम् अपेक्षितं. तर्हि आद्यस्यन्दनं प्रति कारणं इदानीं तत्र यदा क्रिया उत्पद्यते हस्ते तदा प्रयत्नः अपेक्षते, हस्ते गुरुत्वम् अपेक्षते, एवं संयोगः अपेक्षते. यदि गुरुत्वं न भवति चेत् कस्मिंश्चित् पदार्थे गुरुत्वं यदि न भवति चेत् तर्हि अवश्यं मनसि क्रिया भवति खलु. तदेव सत्प्रत्यय इति अत एव मया उक्तं. तत्र सत्प्रत्ययकर्म न तद् प्रयत्नपूर्वकं न इति. अतः तस्मिन् स्थले किं भवति, यत्र हस्तावच्छेदेन आत्मनि कश्चित् प्रयत्नः उत्पद्यते एवं तादृश आत्महस्तसंयोगात् अग्रे हस्ते क्रिया उत्पद्यते इति एकम्. अपरं यदा हस्तसंयुक्ते मुसले यन्त्रं चलति यदा हस्तसंयुक्ते मुसले कर्मणः उत्पत्तिः तत्र कारीतिः इत्युक्तौ हस्तावच्छिन्ने आत्मनि प्रयत्नः उत्पद्यते. तेनैव प्रयत्नेन पूर्वोक्तरीत्या हस्ते क्रिया नाम आत्महस्तसंयोगात् हस्ते क्रिया उत्पद्यते. हस्तमुसलसंयोगः अस्ति, मुसले च गुरुत्वमपि अस्ति इति कृत्वा तत्र किं भवति, तेनैव तं प्रयत्नं तस्य प्रयत्नस्य सहकार्यं किं सहकार्यं किं तत्र कश्चित् शब्दः प्रयुक्तः अस्ति एकः, किमपि साचिव्ये इति कश्चित् शब्दः प्रयुक्तः. सहकृतत्वं हा तदेव. तर्हि तादृशप्रयत्न साचिव्यं लब्ध्वा सः मुसलहस्तसंयोगः एव मुसलेपि कर्म उत्पादयति इति स्वीक्रियते. इदानीं यदा मुसल उलूखलसंयोगः भवति, उलूखलसंयोगे सति पुनः उलूखलं मुसलम् उपरि गच्छति इति स्वीक्रियते. तर्हि तत्र कथम् इति किञ्चित् प्रतिपाद्यते अभिः. प्रथमतः मुसले क्रिया तु पूर्वोक्तरीत्या एव नाम हस्तावच्छिन्ने आत्मनि प्रयत्नः उत्पद्यते, आत्महस्तसंयोगात् हस्ते क्रिया, हस्तमुसलसंयोगात् मुसले क्रिया उत्पद्यते. एवं यदा मुसले क्रिया नाम सा कीदृशी क्रिया इत्युक्तौ उपरि नयनरूपा क्रिया उत्पन्ना, उत्क्षेपणरूपा क्रिया उत्पन्ना. यदा च पुनः अभिघातः कर्तव्यः उलूखलेन सह तदा मध्ये एव तेन कर्मणा पुनः एक वेगः इति तत्र मुसले वेगः उत्पाद्यते. एवञ्च वेगेन तादृशकर्मणा उलूखलमुसलसंयोगः भवति. यदा नाम सः अभिघाताख्यः इति उच्यते, तादृश उलूखलमुसलसंयोगः वेग किं वेगसचिवः वेगसहकृतः किं करोति इत्युक्तौ मुसले एकां क्रियाम् उत्पादयति नाम ऊर्ध्वगमनरूपक्रियाम् उत्पादयति. तादृशस्य मुसलस्य हस्तेन यः संयोगः अस्ति सोपि पूर्वोक्तवेगं वेगसचिवः सन् सः हस्तेपि क्रियाम् उत्पादयति इति कृत्वा पुनः अतः यदा वेगेन प्रक्षिप्यते तदा पुनः यदुपरि आगमनं भवति मुसलस्य तत् अनया रीत्या स्वीक्रियते इति एवं रीत्या अवहननं भवति. सभायां